ओम श्री गुरुभ्यो नमः हरिः ओम गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सेदसादनं श्रीमहागणाधिपतये नमः प्रणो देवी सरस्वती वाजभिर्वाजिनीमती धीनाम वित्रियवतु श्री महासरस्वत्यै नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे सदाशिवसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् सद्गुरुचरणारविन्दाभ्यां नमः श्रीगुरुभ्यो नमः हरिः ॐ देवीं वाचमजलयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशमूर्जन्दुहानाधेनुर्वागस्म नु पशुष्ठुदयितु न पेरु आर्यसोमयादुल गांगेय शर्म నేను కృష్ణయజుర్వేద క్రమాంత స్వాధ్యాయని. ఇప్పుడు నేను చెప్పబోయే ప్రశ్నము 1వ కాండ 3వ ప్రశ్నం చెబుతున్నాను. మధుదౌర్గవ్యం పితేవ పుత్రమవిరక్షతాదిమం తస్మై తే ప్రతిహర్యతే జాతవేదో విచర్షనే అగ్నే జనామి సుష్టుతిం దివస్పరి ప్రథమం జగ్నే అగ్నిరస్మద్వితీయం పరిజాతవేదాః तृतीयमुपसुरमनाजस्रविन्धानेरञ्जरते स्वाधीः शुचिः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृते विराहुतः दृशानो रक्तव्याव्यद्योर्दुर्मर्शमायुश्रेरुचानः अग्निरमृतो अभवद्वयो विरयते नन्द्योर्जन यत्सुरेताः आयदिशे प्रपतिन्ते जहानच्युचरेतोऽरिषिक्यन्द्योरभीके अग्निशर्दमनुमद्युवानग्निस्वादिगिन्द्रयत्सूदयच्चाशतेजीयसामनसात्वतउतशिक्षस्वमत्यस्य शिक्षोः अग्नेरायोर्दमस्य प्रभूतो भूयामते सुष्ठुदयश्चवस्वः अग्ने सहन्दमामरज्युम्नस्य प्रासहारयम् विश्वायश्च ऋषणीरभ्यासावाजेषु सा सहत तमग्ने प्रदाशजगुरयगुंसः स्वहावर तगुहि सत्योऽद्भुतो दातावादस्य गोमदः उक्षान्नाय वशान्नाय सोमपृष्ठाय मेधसे स्तोमैर्विधेमाग्नये वद्माहि सोनो अस्यद्मसद्वा चक्रे अग्निर्जनुषा ज्मान्नम् सत्वन्न ऊर्जसन ऊर्जन् धाराजेव जेनभृगे क्षेष्यन्तः अग्नायोगं शिववसा सुवोर्जमिषञ्जनः अरेवाधस्वदुच्छुनाम् अग्ने पवस्व स्वपा अस्मे वर्चस्वीर्यम् ददत् पोषकम् रयिम् मयि अग्ने पावक रोचिषा मन्द्रय देवजिह्वया आदेवान् वक्ष्येक्षिषा स नः पावक दीदिभोऽग्ने देवागो इहावः उपयड्डगो हविश्च नः अग्निशुचे वरतमश्रुचर्वे प्रशुचे कविः शुचिरोचताहुतः उदग्ने शुचजस्तव शुक्राभ्राजन्तेरुदे तव ज्योतिविश्यर्चयः हरिः ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु.